ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं धर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं हृतम् अस्मि सत्यम् अस्मि अवत्वं माम् अववक्तारम् अवशोदारम् अवधातारम् अवधातारम् अवाननोचानपशिष्यम् अवपश्चातात् अवपुरस्तात् अवदक्षिणातात् अवचोर्ध्वातात् सर्वतो मां पाहि पाहि समन्तात् त्वमयः त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्द अद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वमेष्ठति त्वं भूमिरापलो नलो नीलो नभः त्वं चत्वारि पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं शक्तित्रयात्मकः त्वयो ध्यायन्ते नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्र त्वम् इन्द्र त्वम् अग्नि त्वं वायु त्वं सूर्यो त्वं चन्द्रमा त्वं ब्रह्म भूर्भुवस्वरो गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्घ्येन्द्रलिङ्गसितं कारेण रुद्धम् एतत् अनुस्वरूपम् अकारः पूर्वरूपम् मकारो मध्यमरूपम् अनुस्वारः शान्तिरूपम् बिन्दुत्तररूपम् नादसन्धानम् सगुम्बिता सन्धिः श्रीशा गणेशविद्या गणकर्षिः निचर्गायत्री छन्दः ॐ गणपतये नमः एकदन्तं चतुर्हस्तं पाशमकुशधारणं रथन्तवर्णं हस्ते बिभ्राणमोषकध्वजं रक्तं लम्बोदरं शूर्पकर्णरक्तवाससं रक्तगन्धानुलिप्ताङ्गो रक्तपुष्पैः सपूजितं भक्तानुकम्पितं देवं जगत्कारणम् अच्युतम् आयुर्भूतं च विष्णु प्रकृते पुरुषात् परं येन ध्यायन्ति नो नित्यं स योगेन नामवरः नमो रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्तविघ्नविनाशिनि श्रीवरदमूर्तये नमो नमः।